నారాయణీయం దశకం 95 ఆదౌ హైరణ్యగర్భీం తనుమవికలజీవాత్మికామాస్థితస్త్వం జీవత్వం ప్రాప్య మాయా గుణగణకచితో వర్తసే విశ్వయోనే తత్రోద్వృద్ధేన సత్వేన తు గుణయుగళం భక్తిభావం గతేన చిత్వా సత్వం చ హిత్వా పునరనుపహితో వర్తితా హేత్వమేవ సత్వోన్మేషాత్ కదాచిత్ ఖలు విషయరసే దోషబోధేऽपि భూమన్ భూయోऽప్యేషు ప్రవృత్తిः సతమసి రజసి ప్రోద్ధతే దుర్నివారా చిత్తం తావద్గుణా చ క్రతిథమిహ మిథస్థాని సర్వాణి రోద్ధుం तुर्ये त्वय्येकभक्तिशरणमिति भवान् हंसरूपीण्यगादीत् सन्ति श्रेयांसि भूयां स्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाच्च शान्ता बहुविधगतयः कृष्ण तेभ्यो भवेयुः त्वं चाचख्यातसख्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात् त्वद्भक्त्या तुष्टबुद्धेः सुखमिह चरतो विच्युता सस्य चासाः सर्वाः स्युः सौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः सोऽयं कल्विन्द्रलोकं कमलजभवनं योगसिद्धि च हृद्याः नाकाङ्क्षन्त्येतदास्तां स्वयमनोपतिते मोक्षसौख्येऽप्यनीहः त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रियाशान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चम् त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मदः क्वेन्द्रियाणां चित्ताद्रीभावमुच्छैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुध्येत् कथं वा किमु बहुतपसा विद्यया वीतभक्तेः त्वद्गाथा स्वादसिद्धां जनसततमरीमृज्यमानो ययमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथा व्यस्तया तर्ककोट्या ध्यानन्ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्र न्यस्ताक्षः पूरकाद्यैर्जित पवनपतच्चित्तपद्मं त्ववाञ्छम् ऊर्ध्वाङ्ग्रं भावयित्वा रविविदुशिखिनः संविचिन्त्योपरिष्टात् तत्रस्तं भावये त्वां सजलजलधरश्यामलं कोमलाङ्गम् आनीलश्लेक्षकेशं ज्वलितमकरसत्कुण्डलं मन्दहासा स्यन्दार्धं कौस्तुभश्री परिगतवनमालोरुहाराभिरामं श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं चारुस्निग्धोरुमम्भो रुहललितपदं भावयेऽहं भवन्तं सर्वाङ्गेष्वङ्गरङ्गत् कुतुकमिति मुहुर्धारयन्निशचित्तं तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनन्तु चेतः परमसुखचिदद्वैतरूपे वितन्वन्
अन्यन्नो चिन्तयेयं मुहुरुति समुपारूढयोगो भवेयं यत्तं त्वद्ध्यानयोगे सति पुनरणिमाद्यष्टसंसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे त्वत्सम्प्राप्तौ विलम्बा वहमखिलमिदं नाद्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात्। नारायण अखिलगुरो भगवन्नमस्ते।